ॐ नमो भगवते वासुदेवाय। श्रीशुक उवाच एवं चर्चितसङ्कल्पो भगवान् मधुसूदनः आससादाथ चाणूरं मुष्टिकं रोहिणीसुतः हस्ताभ्यां हस्तयोर्बद्ध्वा पद्भ्यामेव च पादयोः विचकर्षतुरन्योन्यं प्रसह्य विजिगीषया अरत्नी द्वे अरत्निभ्याञ्जानुभ्याञ्चैव जानुने शिरःशीर्ष्णोरसोरस्तावन्योन्यमभिजघ्नतुः परिभ्रामणविक्षेपपरिरम्भावपातनैः उत्सर्पणापसर्पणैश्चान्योन्यं प्रत्यरुन्धताम् उत्थापनैरुन्नयनैश्चालनैस्थापनैरपि परस्परं जिगीषन्तावपचक्रतुरात्मनः तद्बलाबलवद्युद्धं समेताः सर्वजोषितः ऊचुः परस्परं राजन् सानुकम्पावरोधशः महानयं बता धर्म एषां राजसभासदा ये बलाबलवद्युद्धं राज्ञोन्विच्छन्ति पश्यतः वज्रसार सर्वाङ्गौ मल्लौ शैलेन्द्रसन्निभौ क्वचाति सुकुमाराङ्गौ किशोरौ नाप्तयौवनौ धर्मव्यतिक्रमो ह्यस्य समाजस्य ध्रुवं भवेत् यत्राधर्मः समुत्तिष्ठेन्न स्थेयं तत्र कर्हिचित् न सभां प्रविशेत् प्राज्ञः सभ्यदोषाननुस्मरन् अब्रुवन् विब्रुवन्नज्ञो नरः किल्बिषमश्नुते वल्गतः शत्रुमभितः कृष्णस्य वदनाम्बुजम् वीक्ष्यतां श्रमवार्युक्तं पद्मकोशमिवाम्बुभिः किन्न पश्यत रामस्य मुखमाताम्रलोचनम् मुष्टिकं प्रति सामर्षं हाससंरम्भशोभितम् पुण्यावतव्रजभुवो यदयन्द्रिलिङ्गगूढः पुराणपुरुषो वनचित्रमाल्यः गाः पालयन् सह बलक्वणयंश्च वेणुं विक्रीडयाञ्चति गिरित्ररमार्चिताङ्घ्रिः गोप्यस्तपः किमचरन् यदमुष्यरूपं लावण्यसारमसमोर्ध्वमनन्यसिद्धम् दृग्भिः पिबन्त्यनुसवाभिनबन्धुरापमेकान्तधाम यशसश्रिय ऐश्वरस्य यादोहने वहनने मथनोपलेपप्रेङ्खेङ्खनार्भर्द्वितोक्षणमार्जनादौ गायन्ति चैनमनुरक्तधियोश्रुकण्ठ्यो धन्याव्रजस्त्रिजवुरुक्रमचित्तयानाः प्रातर्व्रजाद्व्रजत आविशतश्च सायं गोभिः समं क्वणयतोऽस्य निशम्य वेणुम् निर्गम्य तूर्णमबलाः पथि भूरि पुण्याः पश्यन्ति सस्मितमुखं सदयावलोकम् एवं प्रभाषमाणासु स्त्रीषु योगेश्वरो हरिः शत्रुं हन्तुं मनश्चक्रे भगवान् भरतर्षभा सभया स्त्रीगिरः श्रुत्वा पुत्रस्नेहशुचातुरौ पितरावन्वतप्येतां पुत्रयोरबुधौ बलम् तैस्तैर्नियुद्धविधिभिर्विविधैरच्युतेतरौ युयुधाते यथान्योन्यं तथैव बलमुष्टिकौ भगवद्गात्रनिष्पातैर्वज्रनिष्पेषनिष्ठुरैः चाणूरो भज्यमानाङ्गो मुहुर्ग्लानिमवापः सस्येन वेग उत्पत्य मुष्टीकृत्य करावुभौ भगवन्तं वासुदेवं क्रुद्धो वक्षस्य बाधत नाचलत्तत्प्रहारेण मालाहत इव द्विपः बाह्वोर्निगृह्य चाणूरं बहुशो भ्रामयन् हरेः भूपृष्ठे पोथयामास तरसा क्षीणजीवितम् विस्रस्ताकल्पकेशस्रगिन्द्रध्वजैवापतत् तथैव मुष्टिकः पूर्वं स्वमुष्ट्याभिहतेन वै बलभद्रेण बलिना तलेनाभिहतो भृशम्
प्रवेपितः सरुधिरमुद्वमन्मुखतोर्दिदः व्यसुः पपातोर्व्युपस्थे वाताहतैवाङ्घ्रिपः ततः कूटमनुप्राप्तं रामः प्रहरतां वरः अवधील्लीलया राजन् सावज्ञं वाममुष्टिना तर्ह्येव हि शलः कृष्णपदापहतशीर्षकः द्विधा विदीर्णस्तोशलक उभावपि निपेततुः चाणूरे मुष्टिके कूटे शले तोशलके हते शेषाः प्रदुद्रुवुर्मल्लाः सर्वे प्राणपरीप्सवः गोपान् वयस्यानाकृष्य तैः संसृज्य विजह्रतुः वाद्यमानेषु तोर्येषु बल्गन्तौरुतनूपुरौ जनाः प्रजहृषुः सर्वे कर्मणा रामकृष्णयोः ऋते कंसं विप्रमुख्याः साधवः साधु साध्विति हतेषु मल्लवर्येषु विद्रुतेषु च भोजराट् न्यवारयत्स्वतोर्याणि वाक्यञ्चेदमुवाचः निस्सारजत दुर्वृत्तौ वसुदेवात्मजौ पुरात् धनं हरत गोपानां नन्दं बध्नीत दुर्मतिम् वसुदेवस्तु दुर्मेधा हन्यतामाश्वसत्तमः उग्रसेनः पिता चापि सानुगः परपक्षगः एवं विकथमाने वै कंसे प्रकुपितो व्ययः लघिं नोत्पत्यतरसा मञ्चमुत्तुङ्गमारुहत तमाविशन्तमालोक्य मृत्युमात्मन आसनात् मनस्वे सहसोत्थाय जगृहे सोऽसि चर्मणे तं खड्गपाणिं विचरन्तमाशुष्येनं यथा दक्षिणसव्यमम्बरे समग्रहीद्दुर्विषहोऽग्रतेजा यथोरगं तार्क्ष्यसुतः प्रसह्य प्रगृह्य केशेषु चलत्किरीटं निपात्य रङ्गोपरि तुङ्गमञ्चात् तस्योपरिष्टात् स्वयमब्जनाभः पपात विश्वाश्रय आत्मतन्त्रः तं सम्परेतं विचकर्ष भूमौ हरिर्यथेभं जगतो विपश्यतः हा हेति शब्दः सुमहांस्तदा भूदुदीरितः सर्वजनैर्नरेन्द्र स नित्यदोद्विग्नधिया तमीश्वरं पिबन् वदन् वा विचरन् स्वपञ्छ्वसन् ददर्श चक्रायुधमग्रतो यस्तदेव रूपं दुरवापमाप तस्यानुजा भ्रातरोष्टौ कङ्कन्यग्रोधकादयः अभ्यधावन्नभिक्रुद्धा भ्रातुर्निर्वेशकारिणः तथातिरभसांस्तांस्तु संयत्तान् रोहिणीसुतः अहन् परिघमुद्यम्य पशूनिव मृगाधिपः नेदुर्दुन्दुभयोऽव्योम्नि ब्रह्मेशाद्या विभूतयः पुष्पैः किरन्तस्तं प्रेताः शशंसुर्ननृतुस्त्रियः तेषां स्त्रियो महाराजसुहृन्मरणदुःखिताः तत्राभीजुर्विनिघ्नन्तः शीर्षाण्यश्रुविलोचनाः शयानान् वीरशय्यायां पतीनालिङ्ग्यशोचतीः विलेपुः सुस्वरन्नार्यो विसृजन्त्यो मुहुःशुचः आनाथप्रियधर्मज्ञकरुणानाथवत्सला त्वया हतेन निहता वयन्ते सगृहप्रजाः त्वया विरहिता पत्या पुरीयं पुरुषर्षभा न शोभते वयमिव निवृत्तोत्सवमङ्गला अनागसान् त्वं भूतानां कृतवान् द्रोहमुल्बणम् तेने मां भोदशान्नीतो भूतधृक्कोलभेतशम् सर्वेषामिह भूतानामेष हि प्रभवाप्ययः गोप्ता च तदवध्याजेन क्वचित् सुखमेधते श्रीशुक उवाच राजयोषित आश्वास्य भगवान् लोकभावनः यामाहुर्लौकिकीं संस्थां हतानां समकारयत् मातरं पितरं चैव मोचयित्वाथ बन्धनात्
कृष्णरामौ ववन्दाते शिरसा स्पृश्य पादयोः देवकी वसुदेवश्च विज्ञाय जगदीश्वरौ कृतसंवन्दनौ पुत्रौ सस्वजातेन शङ्कितौ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे कंसवधो नाम चतुश्चत्वारिंशोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनम्। गोविन्द गोविन्द।